Om Tri Gurubhyo Namaha Hari Om Shanno Mitra Shambharunaha Shanno Bhavatvalyama Shanna Indra Brihaspatihe Channo Vishnu Rukramaha Namo Brahmane Namaste Vayo Tvameva Pratyaksham Brahmasi Tvameva Pratyaksham Brahma Vadishyami Pritam Vadishyami Satyam Vadishyami Tanmam Avatu Tadvaktaram Avatu Avatu Mam Avatu Vaktaram Om Shanti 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 Shiksham Vyakhyasyamaha Varnaswaraha Matrabalam Samasantanaha Ityukta Shikshadhyayaha Sahanau Yashaha Sahanau Brahma Vartasam Athatasagam Hitaya Upanishadam Vyakhyasyamaha Panchasvadhikaraneshu Adhilokamadhijyaudishamadhividyamadhiprajamadhyatmam Tamahasagam Hitayityachakshate Athadhilokam Prithivipurvarupam Dyauruttararupam Akashasandhihi Vayusandhanam Ityadhilokam Athadhijyautisham Agnipurvarupam Adityauttararupam Apasandhihi Vaidyutasandhanam Ityadhijyautisham Athadhi vidyam Ajaryapurvarupam Antevasyuttararupam Vidyasandhihi Pravachanagam sandhanam Ityadhi vidyam Athadhi prajam Matapurvarupam Pitottararupam Prajasandhihi Prajananagam sandhanam Ityadhi prajam Athadhyatmam Adharaghanupurvarupam Uttaraghanuruttararupam Vaksandhihi Jikvasandhanam Ityadhyatmam Yitima mahasagam chitaha Yayeva metabhaha sagam chitavyakhyata veda Sandhiyate prajaya pashubihi Brahma varchasena nadyena suvargena lokena Yaschandasamishabho vishvarupaha Chandobhyodhyamrita atsambhabhuva Samendra medhaya sprinotu Amritasya devadharano bhuyasam Shariram me vicharshanam Jikva me madhumattama Karna abhyam bhuri vishruvam Brahmana kochosi medhaya vigitaha Shrutam me gopaya Avaganti vitanvana Purvana chidamatmanaha Vasagam sivamagavascha Annapane cha sarvada Tato me sriyamavaha Lomasham pasubhissaka swaha Amayantu brahmacharina swaha Vimayantu brahmacharina swaha Pramayantu brahmacharina swaha Damayantu brahmacharina swaha Shamayantu brahmacharina swaha Yashojane jani swaha
श्रेयानिवस्य सोसानि स्वाहा तं त्वाभग प्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रचाखे निभगाखं त्वयि मृजे स्वाहा यथा पः प्रवधायन्ति यथा मासा अघर्जरम् एवं माम् ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभागे प्रमापद्य स्वा भूर्भुवः सुभरिति वा एतास्तिस्रो व्याकृतयः तासामुखस्मैतान् चतुर्थी माहाचमस्यः प्रवेदयते महयिनि तद्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयम् लोकः भुवयित्यन्तरिक्षम् सुभरित्यसौ लोकः महयित्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुवयिति वायुः सुभरित्यादित्यः महयिति चन्द्रमाः चन्द्रमसा वाव सर्वाणि द्योतेकम् चिमहीयन्ते भूरिति वा ऋचः भुवयिति सामानि सुवरिति यजोगंषि महयिति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुवयित्यपानः सुवरिति व्यानः महयित्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तव एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याकृतयः त्वायो वेद स वेद ब्रह्म सर्वेऽस्मै देव बलिमापहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयम् पुरुषो मनोमयः अमृतो किरण्मयः अन्तरेण तालुके य एषस्तन इव बलम् वदे सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठते भुवयिति वायौ सुभरित्यादित्ये महयिति ब्रह्मणे आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरम् ब्रह्म सत्यात्मप्राणारामम् मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीन योग्योपास्व पृथिव्यन्तरिक्षम् द्यौर्दिशो वा तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानो वान उदानः समानः चक्षुश्रोत्रम् मनो वाक्त्वग् चर्ममागम् सज्ञस्नावास्ति मज्जा एतदधिविधाय ऋषिरवोचत् पाङ्क्तम् वा इदगम् सर्वम् पाङ्क्ते नैव पाङ्क्तज्ञः स्पृणोतीति ओमिति ब्रह्म ओमितीदगम् सर्वम् ओमित्येतदनुकृतिघस्म वा अप्योच्छ्रावयेत्याच्छ्रावयन्ति ओमिति सामानि गायन्ति ओगम् शोमिति शस्त्राणि जगंसन्ति ओमित्यध्वर्युः प्रतिघरम् प्रतिगृणाति ओमिति ब्रह्मा प्रसौदे
ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति पृथं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च धमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजादिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति न कोमौद्गल्यः तद्धितपस्तद्धितपः अहम् वृक्षस्य रेरिव कीर्तिः पृष्ठम् गिरेरिव ऊर्ध्वपवित्रो भाजिनीव स्वमृतमस्मि द्रविणगुम् सवर्चसम् सुमेध अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् वेदमनोच्याचार्योऽन्ते वासिनमनुशास्ति सत्यम् वद धर्मम् चर स्वाध्यायान्मा प्रमद आचार्याय प्रियम् धनमाकृत्य प्रजातन्तुम् माप्यवच्छेत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्याम् न प्रमदितव्यम् देवपितृकार्याभ्याम् न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागं सो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् क्रिया देयम् धिया देयम् संविदा देयम् अथ यदि ते कर्मविचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामा स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामा स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावेत्
तद्भक्तारमावेत् आवेन्माम् आवेद् भक्तारम् ॐ शान्तिः शान्तिः शान्तिः।